व्याख्यां मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् भाष्यव्याख्याने। साम्प्रतं वयं महाभाष्यस्य पंचमाध्यायस्य प्रथमपादस्य विचारं कुर्मः। अद्य पूर्वं पूर्णार्धाठन इति सूत्रस्य अनन्तरं समवत्यवहरति पचति कुलिजालुक्खौ च तदस्य परिमाणं संख्यायाः संज्ञा संघसूत्राध्ययनेषु एतत् सूत्राणां व्याख्यानं यथासमयम् अद्यैव भवति। तत्रादौ पूर्णार्धाठन इति सूत्रविषये काशिकाकारः किं विचारयति तावत् पूर्वं विचारयामः। काशिकाकारः कथयति पूर्णवाचिनः शब्दात् अर्धशब्दाच्च ठन प्रत्ययः भवति तदस्मिन् आवृद्धि आय लाभ शुल्कोपदा दीयते एतेषु अर्थेषु। अर्थात अत्र एतस्मिन् सूत्रे अत्र तदस्मिन् विद्याय लाभ शुल्कोपदा दीयते इति सूत्रस्य अनुवृत्तिर्भवति। तेन सप्तम्यन्तः यः पूर्णार्थवाची शब्दः अथ च अर्धशब्दः तत्र क्षम्यतां प्रथमान्तः यः पूर्णवाची शब्दः अर्धशब्दश्च तत्र अस्मिन् तत्र तदस्मिन् तत्र एतद्विषये तत्र वृद्धि आय लाभ शुल्क उपदा दीयते इति तस्मिन् अर्थे अत्र ठन प्रत्ययः भवति। अत्र ठक् प्रत्ययः टिठन् प्रत्ययः अनयोः अपवादः एतत् सूत्रं वर्तते। फलतः अत्र यथा पूर्णप्रत्ययान्तः शब्दः वर्तते द्वितीयशब्दः तत्र द्वितीयः वृद्धिः आयः लाभः शुल्कः उपदा वा दीयते इति विग्रहे अत्र द्वितीय शब्दात् ठन प्रत्यय कृते सति द्वितीयकः एवं तृतीयकः पांचमिकः सप्तमिकः एते शब्दाः सिद्ध्यन्ते। एवं अर्धः अत्र वृद्धिः आयः लाभः शुल्कः उपदा वा दीयते इति विग्रहे अर्धशब्दात् अत्र ठन प्रत्यय कृते अर्धिकः इति शब्दः सिद्धः भवति। अर्धशब्दः अत्र रूपकार्धस्य रूढिः वर्तते एवं अत्र ग्रहीतव्यं वर्तते। अत्र भाष्यकारः कथयति ठन प्रकरणे अनन्तादुपसंख्यानम् अर्थात् ठन प्रकरणे अनन्तादुपसंख्यानं कर्तव्यम्।
अनन्तादुपसंख्यानम् एतस्य तात्पर्यं वर्तते यत् पूर्ण प्रत्ययान्त शब्दः यः वर्तते सः कस्यचित् अन्ते स्यात् तथा भूतः यः शब्दः तस्मात् न भवेत् केवलं पुराण प्रत्ययान्तात् अर्ध शब्दादेव ठन प्रत्यय स्यात् इति एतस्य तात्पर्यम्। ठन प्रकरणे अनन्तादुपसंख्यानं कर्तव्यं द्वितीयिकः तृतीयिकः इति स्यात् किं पुनः कारणं न सिद्ध्यति पूर्णात् इत्युच्यते न चैतत् पूर्णान्तम् अनैतत् पर्यवसन्नम्। अर्थात् अत्र पूर्णात् इत्युच्यते अर्थात् अत्र पूर्ण प्रत्ययान्त इति विषये उच्यते न चैतत् पूर्णान्तम् एतत् पूर्णान्तम् नास्ति अनैतत् पर्यवसन्नम् अनैतत् पर्यवपन्नं वर्तते। तात्पर्यम् एतस्य किमस्ति भाष्यकारस्य एतद् विषये अत्र कैयटः समादधाति कथयति यथा गोस्त्रीसर्जनस्य इत्यत्र स्त्री शब्देन स्त्र्यधिकार विहितानां टाव् गीवादि प्रत्ययानां ग्रहणं भवति एवमेव अत्रापि पूर्णाधिकार विहिताः अत्र ये तत्र डडादयः प्रत्ययः सन्ति समेषाम् अत्र ग्रहणं भवति। तेन द्वितीयकः तद्वयोः पूर्णः भागः इत्यत्र अत्र त्रिशब्दात् अत्र तीय प्रत्ययः भवति अनन्तरं पूर्णात् भागे तीयादन् इति स्वार्थे अत्र अनुप्रत्ययः। अतः एवं भूतः यः द्वितीय शब्दः अन्नन्तः वर्तते तस्मादपि ठन् प्रत्ययः स्यात् एतदर्थम् एतत् कथनं वर्तते ठन् प्रकरणे अनन्तादुपसंख्यानम्। यतो हि पूर्णात् भागे तीयादन् इत्यनेन स्वार्थे अत्र द्वितीय शब्दात् तृतीय शब्दात् तत्र अन प्रत्ययः स्वार्थे भवति सः अनन्तः भवति अयं तत्र पूर्ण प्रत्ययान्तः न भवति इति कृत्वा अनन्तात् इति वक्तव्यम् इति एतस्य तात्पर्यं वर्तते। अतः अत्र द्वितीयः वृद्धादिः अत्र अस्मिन् दीयते इति ठन् प्रत्ययः अत्र भवति एवं तात्पर्यम् एव अस्ति अतः अनन्तादेव कार्यम् अत्र करणीयम् अर्थात् ठन् प्रत्ययः विधेयः। एतस्य विषये भाष्यकारः समादधाति पूर्णं नामार्थः तमार्थ तीय शब्दः पूर्णं सोऽसो भवति। अर्थात् पूर्णं नामार्थः प्रातिपदिकार्थः इत्यर्थः सः तत्र पूर्णार्थे वर्तते। अर्थात् अन् प्रत्यये कृते सत्यपि अत्र पूर्णार्थकः अत्र नामार्थः भवति यतो हि अन् प्रत्ययः यः विहितः भवति सः स्वार्थे विहितः भवति अतः तस्य कश्चन भिन्नः अर्थः न भवति पूर्णार्थं विहाय फलतः अत्र द्वितीय शब्दः तृतीय शब्दः अन्नन्तोऽपि अत्र पूर्णार्थकः भवति इति कृत्वा अत्र न कश्चन दोषः। अतएव भाष्यकारः कथयति पूर्णं नामार्थः तमर्थमाह तीय शब्दः पूर्णं सह असौ भवति पूर्णान्तात् स्वार्थे भागे अन् सोऽपि पूर्णं भवत्येव अर्थात् सोऽपि पूर्णम् अर्थमेव कथयति अतः न कश्चन दोषः फलतः अनन्तात् इति वक्तव्यम् एतस्य कथनस्यापि आवश्यकता नास्ति। चेत् तत्र अन् प्रत्ययः कमपि भिन्नम् अर्थं कथयेत् तर्हि तत्र दोषः स्यात् किन्तु तथा न अत्र अन् प्रत्ययः विधीयमानः अन् प्रत्ययः पूर्णार्थाभिधायित्वात् पूर्ण अत्र व्यपदेशः भवत्येव भिन्नः व्यपदेशः न भवति इति एवं बोध्यम्। अग्रे सूत्रं भवति अत्र संभवत्यवहरति पचति। तो संभवत्यवहरति पचति इति सूत्र विषये अत्र काशिकाकारः कथयति प्रथमान्तात् हरति क्षमतां द्वितीयान्तात्
हरति वहति आवहति एवं एतेषु अर्थेषु यथा विहितं प्रत्ययः भवति अत्र प्रकृति विशेषणं भवति भारात् वंशादिभ्यः यः भारशब्दः तदन्तात् प्रातिपदिकात् अत्र हरति वहति आवहति इत्यर्थे अत्र यथा विहितं प्रत्ययः भवन्ति। यथा वंशभारं हरति वहति आवहति इति विग्रहे अत्र वंशभार शब्दात् ठक् प्रत्यये कृते सति भारिकः एवं कुटज भारं वहति वल्वज भारं वहति इत्यत्रापि तथैव कुटज भार शब्दात् वल्वज भार शब्दात् ठक् प्रत्यये कृते सति कौटज भारिकः वल्वज भारिकः एते शब्दाः सिद्ध्यन्ते। भारादिति किम् भारात् वंशादिभ्यः इति कथनस्य किं तात्पर्यं वर्तते तत्र भारात् इति विषयः। अत्र व्रीभरणे धातुः इत्यस्य स्थाने अत्र ह्री धातुः भवति चेत् वंशं हरति इति स्यात्। तो वंशं तत्र बिभर्ति इति विग्रहे अत्र उत्पन्नति इति सूत्रेण अण् प्रत्यये कृते सति वंशभारः इति भवति कुटजभारः भवति वल्वजभारः भवति ह्री धातुः अत्र चेत् स्यात् तर्हि वंशहारः कुटजहारः वल्वजहारः अत्र भारशब्दस्य अभावात् अत्र न भवति ठक् प्रत्ययः। एवं वंशादिभ्यः इत्यस्य कथनस्य विषयवति तत्र व्रीहिं भरति इति व्रीहिं बिभर्ति इति व्रीहिभारः अत्रापि न भवति यतोहि अत्र वंशादि शब्दाः न वर्तन्ते इति कृत्वा अत्र न भवति। अतः अत्र भिन्नः एव प्रत्ययः जायते। अपरा वृत्तिः वर्तते वंशभारात् वंशादिभ्यः इति भारभूतेभ्यः वंशादिभ्यः इत्यर्थः भार शब्दः अर्थद्वारेण वंशादीनां विशेषणं भारभूतान् वंशान् हरति इति वांशिकः कौटजिकः बाल्यजिकः एवं रूपेण अपि भिन्नः अपि अर्थः एतस्य भवति। अत्र भारादिकिं वंशं हरति वंशादिभ्यः इति किं भारभूतान् व्रीहीन् भरति। फलतः एवं रूपेण एतत् सूत्रस्य अर्थद्वयं कृतम् अत्र ग्रन्थकृता। सूत्रार्थद्वयमपि चैतत् आचार्येण शिष्याः प्रतिपादितः तदुभयमपि ग्राह्यम् इति कथनं वर्तते। अर्थात् उभौ अपि अर्थौ ग्राह्यौ तेन हरति देशान्तरं प्राप्यति चोरयति वा वहति क्षिप्य धारयति व इत्यर्थः आवहति उत्पादयति एवं रूपेण एतेषां कथनं वर्तते। प्रश्नः भवति अत्र वंशादिभ्यः इत्यनेन तत्र वंशादिगणे पठिताः के शब्दाः भवन्ति तत्र कथयति काशिकाकारः वंश कुटज बल्वज मूल अक्ष स्थूण अश्मन् अश्व इक्षु खट्वा एते शब्दाः वंशादिगणे पठिताः वर्तन्ते। तो एवं रूपेण एतस्य व्याख्यानं काशिका ग्रन्थे वर्तते। तत्र विषये तत्र भाष्यकारः अत्र वदति अत्र एवमपि विचारणीयं वर्तते यत् एतस्मिन् विषये भाष्यग्रन्थः नास्ति तत्र भिन्नतया अस्माभिः उपपादितं। वस्तुतः अत्र भाष्यग्रन्थः यस्मिन् सूत्रे वर्तते तत् सूत्रं वर्तते सम्भवत्यवहरति पचति इति सूत्रं। क्षम्यताम् अत्रापि द्वितीयान्तात् प्रातिपदिकात् अत्र सम्भवति अवहरति पचति इत्यात्यर्थे यथा विहितं प्रत्ययो भवति अत्र आधेयश प्रमाणानतिरेकः संभवः अत्र वर्तते। आधेयस्य प्रमाणानतिरेकः संभवः उपसंहरणम् अत्र अवहारः विक्लेदनम् अत्र पाकः। एवं प्रस्थं संभवति प्रस्थम अवहरति प्रस्थम पचति इति विग्रहे प्रस्थ शब्दात् अत्र ठक् प्रत्यये कृते सति प्रास्थिकः। एवं कुडवं संभवति कुडवम् अवहरति कुडवं पचति इति कौरविकः एवमेव खारिकः एते शब्दाः एवं भूताः सिद्ध्यन्ते। तो
अत्र खारी शब्दात् अत्र खार्या ईकक इति सूत्रेण अत्र ईकक प्रत्ययः भवति, तेन खारीकः इति शब्दः सिद्ध्यति। अत्र एका जिज्ञासा अपि कृता, ननु च पाके संभवः अस्ति नास्त्यत्र नियोगः प्रस्थं पचति ब्राह्मणी प्रास्थिकी। ननु च पाके संभवः अस्ति, अत्र नियोगः नास्ति, अर्थात प्रस्थं पचति ब्राह्मणी इति प्रास्थिकी इत्यपि भवति, अर्थात अत्र ङि प्रत्यय कृते एवं रूपेण भवति। एवं तत्पचति इति द्रोणात् दण्च इति वार्तिकेनापि अत्र द्रोणं पचति द्रौणी द्रौणिकी इत्यभवति, अर्थात अत्र इन प्रत्ययो भवति, ठक् प्रत्ययो भवति। एवं रूपेण अनयोः प्रयोगः अत्र सिद्धि कृता वर्तते अनेन काशिकाकारेण। अत्रापि भाष्ये अधिकः विचारः नास्ति, केवलम् एतदेव वार्तिकम् अत्र दत्तं वर्तते वार्तिककारेण, तदेव व्याख्यातं भगवता भाष्यकारेण। तत्पचति इति द्रोणादण्च, तत्पचति इति विग्रहे द्रोण शब्दात् अण प्रत्ययः अपि भवति एवं ठक् प्रत्ययोऽपि भवति, तेन द्रोणं प्रचति इति द्रौणी द्रौणिकी इति स्त्रीत्वविवक्षां भवति। अत्र द्रोण पर्विते बृह्यादौ वर्तमानात् द्रोण शब्दात् अत्र अण प्रत्ययः ठक् प्रत्ययस्य भवति, तेन प्रयोगद्वयस्य सिद्धिर्भवति। एवं विचारः एव अत्र वर्तते। अग्रे तावत् सूत्रं वर्तते कुलिजा लुक्खौ च इति सूत्रं वर्तते। एतत् सूत्रस्य विषये अत्र व्याख्यानं वर्तते काशिकाकारस्य, यत्र द्विगोः इति, यतोहि एतस्मात् सूत्रात् पूर्वं द्विगोष्ठंश्च इति सूत्रं वर्तते, अतः द्विगोः इत्यस्य अनुवृत्तिः अत्रापि भवति। तो कुलिज शब्दान्तात् द्विगोः संभवति अवहरति पचति इत्यादिषु अर्थेषु अत्र लुक् भवति, ख प्रत्ययश्च भवति। चकारात् अत्र ठन् प्रत्ययः भवति, अन्यतरस्याम् इत्यस्यापि अत्र अनुवृत्तिः जायते। आढकाचित् पात्रात् खोन्यतरस्याम् इत्यस्मात् सूत्रात्, अन्यतरस्याम् इत्यानुवृत्त्या लुगपि विकल्प्यते, अर्थात लुक् कार्यमपि विकल्पेन भवति, प्रत्ययापि विकल्पेन भवन्ति। ठयः पक्षे श्रवणं भवति, ठय प्रत्ययस्य पक्षे श्रवणं भवति। तेन च अत्र चातुरूप्यं संपद्यते, चातुरूप्यं संपद्यते द्वे कुलिजे संभवति अवहरति पचति वा इति विग्रहे अत्र द्विकुजलकी द्विकुलजीना द्विकुलिजा द्विकुलिजिकी एतानि रूपाणि भवन्ति। अर्थात द्विकुल द्वे कुलिजे संभवति अवहरति इत्यत्र यदा द्विगुसमसः तदा द्विगुसमस्तात् द्विकुलज शब्दात् अत्र यदा ठन प्रत्ययः भवति तदा द्विकुलजिकी इति रूपं भवति। यदा ख प्रत्ययः भवति तदा द्विकुलजीना इति रूपं भवति। यदा लुक् भवति ठन प्रत्ययस्य तदा द्विकुलिजा भवति। यदा ठय प्रत्ययः भवति तदा द्वैकुलिजिकी भवति। एवं रूपेण एतेषां प्रयोगाणाम् अत्र विचारः काशिकाकारेण विहितः वर्तते। एवं परिमाणान्तस्या संज्ञाषाणयोः इत्यत्र कुलिज ग्रहणमपि इष्यते, तेन उत्तरपद वृद्धिमपि अत्र न भवति। एवं अत्र विचारः सञ्जातः। अत्रैव भाष्यकारः किं विचारयति वयं विचारयामः। भाष्यकारः कथि कुलिजाच्चेति सिद्धे लुक्ख ग्रहणानार्थक्यं पूर्वस्मिन् त्रिकभावात् इति वार्तिकं वर्तते। कुलिजाच्चेत्येव सिद्धम्, अर्थात् कुलिजात् इत्येव सूत्रमस्तु। अत्र लुक्खौ इत्यनयोः ग्रहणेन तत्र प्रयोजनं नास्ति, नार्थः लुक्ख ग्रहणेन। प्रश्नः भवति किं कारणं, कस्मात् अत्र कार्यं स्यात्। उच्यते पूर्वस्मात् त्रिकभावात्, पूर्वस्मिन् योगे सर्वे एषः त्रिकः सर्वः एषः त्रिकः निर्दिश्यते।
तो पूर्वसूत्रेषु एतेषां तथा निर्देशः वर्तते। कथं निर्देशः वर्तते पूर्वसूत्रेषु तावद् विचारणीयमस्ति। यतोहि अत्र आढक चिता पात्रात् ख इत्यस्मात् ख इत्यस्य अनुवृत्तिर्भवितुमर्हेत्। द्विगोश्च ठन् इत्यस्मात् ठन् इत्यस्य अनुवृत्तिर्भवति। एवमेव तत्र वैकल्पिके व्यवस्था सत्त्वा तत्र लुकः इत्यस्यापि स्थितिः स्यात्। तत्र अध्यर्थपूर्वात् लुक् इति सूत्रात् अत्र लुकः अपि अनुवृत्तिः स्यात्। एवं अत्र समेषाम् अनुवृत्तिः स्यात्। लुक्खौ च इति कथनस्य आवश्यकता न वर्तते इति भाष्यकारस्य तात्पर्यं वर्तते। किं कारणं पूर्वस्मिन् त्रिकभावात् पूर्वस्मिन् योगे सर्वः एषः त्रिकः निर्दिश्यते द्व्याढिकी द्वाढिकिकी द्वाढिकीना। तो एवं रूपेण यदा अत्र द्वाढिकी अत्र यथा अण प्रत्ययः तदा द्वाढिकी इति भवति, यदा ठन् प्रत्ययः तत्र द्वाढिकिकी इति भवति, यदा च अत्र ख प्रत्ययः तदा द्वाढिकिकी इति भवति। एवं रूपेण अत्र प्रतिपादितम्। एतस्य विषये तत्र प्रदीपकारः अपि प्रतिपादयति यत् कुलिजाच्च इत्येव सूत्रमस्तु तत्र द्विगोष्ठंश्च इत्यनुवर्तते। खोन्यतरस्याम् इति अन्यतरस्यां ख इत्यस्य अनुवृत्तिः वर्तते। तो तत्र ष्ठनखाभ्यां मुक्ते पक्षे तत्र ठञ् प्रत्ययः अर्ध्यर्धपूर्वात् इत्यनेन अत्र लुक् भवति। एवं रूपत्रये सिद्धिः स्यात् एतन्न वक्तव्यम् इति। एवं रीत्या अत्र लुक्खौ च इत्यंशस्य अत्र प्रत्याख्यानं भगवता भाष्यकारेण विहितम्। भगवता भाष्यकारेण किं तत्र वस्तुतः अत्र कात्यायनेन एतस्य प्रत्याख्यानं कृतं वर्तते। अधुना अत्र विचारः भवति यद्यपि अत्र अनुवृत्त्या सर्वं भवितुमर्हति, यतोहि अत्र यथा तत्र कात्यायनेन प्रतिपादितम् अत्र एतेषां समेषाम् अनुवृत्तिः भवितुमर्हेत्। तेन अत्र न कश्चन दोषः इति अनेन आयाति। फलतः अत्र ख प्रत्ययस्यापि ज्ञानं भवति, ष्ठन् प्रत्ययस्यापि ज्ञानं भवति। यथा पूर्वम् उक्तं वर्तते यत् इतः पूर्वं यत् सूत्रं वर्तते तत्र अध्यर्थपूर्वात् इत्यस्मात् अत्र लुकः अपि ज्ञानं स्यात्। अतः एतेषाम् आवश्यकता नास्ति इति वक्तुं शक्यते। तथापि अत्र लुक्खौ च इति कथनेन किं ज्ञापितं भवति, कथम् अत्र भाष्यकारः एवं लुक्खौ च इति पदद्वयस्य अत्र प्रत्याख्यानम् एतस्य कृतवान् इति अत्र किमर्थम् अत्र वर्तते। अत्र एतद्विषये यद्यपि प्रत्याख्यान विषये कैयटः कथयति न च ठञः पक्षे लुगभावेन चतुर्थं रूपं विश्यते इति लुक्ख ग्रहणं वार्तिकृता प्रत्याख्यातम्। भाष्यकारः अत्र आढ्यक चितः इति सूत्रे यत् सूत्रम् इतः पूर्वं वर्तते तत्र आढकाचित् पात्रो खोन्यतरस्याम् इति यत् सूत्रं वर्तते। आढकाचित् इति सूत्रे अत्र अन्यतरस्याम् इत्यस्य ग्रहणं भवति, ख इत्यस्य ग्रहणं भवति इति तत्र पूर्वं वर्तते। तत्र सूत्रे अन्यतरस्यां ग्रहणानुवृत्त्या एतद् भवितुम् अर्हति। तो अत्र वृत्तिस्तु भाष्यविरोधात् चिन्त्यैव इति यत् कथनं वर्तते नागेशस्य तदपि अत्र विचारणीयं वर्तते।
यतो हि कुलजा लुक्खौच इति सूत्रे लुक्ख ग्रहणे विषये क्रियमाणे अन्यतरस्याम् इत्यत्रापि अनुवर्ते तथा च लुको विकल्पः संभवत्येत तेन रूप चतुष्टयस्य प्राप्ति स्यात्। फलतः अत्र लुक न स्यात्। अत्र केवलं तत्र एवमेव ख प्रत्ययः स्यात्, ठन प्रत्ययः स्यात्, ष्ठन प्रत्ययः स्यात्, अथ च लुग तत्र ठन प्रत्यय लुक ख ठन प्रत्ययोः अभावे तत्र अत्र ठञ् प्रत्ययः स्यात्। एवमर्थमेव रूपत्रयस्य सम्पादनाय लुखौ च इति सूत्रे कृतं वर्तते। अन्यथा अन्यतरस्याम् इत्यस्य अनुवृत्तिः कृता वर्तते, तस्य सम्बन्धः लुकि अपि स्यात्, तेन रूपचतुष्टयस्य प्राप्तिः स्यात्। अतः तोत्र वार्तिकृता लुक्ख ग्रहण प्रत्ययेन च लुकः विकल्पः न भवति, रूपत्रयमेव इष्टं भवति। वृत्तिकृतात् रूपचतुष्टय प्रदर्शनं कृतं तद्भाष्य विरोधात् उपेक्षं वर्तते इति एतस्य तात्पर्यं वर्तते। एवं तस्मिन् विषये विचारः प्रदर्शितः। वस्तुतः अत्र एवमपि वक्तुं शक्यते लुक् भवति, खा भवति, एवं चकारात् ष्ठन प्रत्ययः भवति। अतः अत्र रूपत्रयमेव भवति। यदा लुक् तदा अत्र तस्य विषये अत्र यः प्रयोगः अत्र दर्शितः वर्तते। अत्र द्विकुलजा इति एवं रूपेण द्विकुलजी की द्विकुलजीना एवं एव अत्र द्विकुलजिकी द्विकुलजीना द्विकुलजा इति रूपत्रयमेव सिद्ध्यति। अत्र अन्यतरस्याम् इत्यस्य ग्रहणं न करणीयम्, अन्यथा लुग् विकल्पः स्यात्। अतः अत्र अन्यतरस्यां ग्रहणम् अविधाय केवलं रूपत्रयमेव प्रतिपादनीयम्। अत्र काशिकाकारस्य अत्र रूपचतुष्टय प्रदर्शनम् उचितं नास्ति। अतः लुक्खौ ग्रहणं कथं कदा प्रत्याख्यातं भवति, यदा अन्यतरस्याम् इति ग्रहणं क्रियते तदा। फलतः अत्र अन्यतरस्यां ग्रहणम् अत्र अनुवृत्तिम् अविधाय लुक्खौ च इत्यस्यैव ग्रहणमत्र करणीयम् इति प्रतिभाति। अतएव अत्र उच्यते यत् अन्यतरस्याम् इति ग्रहणे अत्र स्थितिः तथा भवितुमर्हेत्। अतः अत्र एवमेव करणीयम्। अतः अन्यतरस्याम् इति ग्रहणम् उपेक्ष लुक्खौ च इति ग्रहणमत्र करणीयम् इति रूपं स्यात्। अन्यथा अन्यतरस्याम् इत्यस्य ग्रहणे सति अत्र रूप चतुष्टयस्य प्राप्तिः स्यात्। यथा पूर्वं रूपचतुष्टय प्रदर्शनं काशिकाकेन स्वग्रन्थे कृतं वर्तते इति एतस्य विषये विचारः आयाति। अतएव अत्र नागेशभट्टः कथयति एतस्य प्रत्याख्यानं तदैव भवति यदा अत्र सूत्रे अन्यतरस्यां ग्रहणानुवृत्तिः क्रियते। अतः अत्र अन्यतरस्यां ग्रहणस्य अनुवृत्तिम् अविधाय तत्र अकृत्वा अत्र कुजा लुक्खौ च इति सूत्रे लुक्खौ च इत्येव ग्रहणं करणीयमेव। अग्रे तावत् सूत्रं वर्तते तदस्य परिमाणम् अथ च संख्यायाः संज्ञा संघ सूत्राध्ययनेषु। अत्र सूत्रद्वयी व्याख्याता वर्तते सहैव भगवता भाष्यकारेण। अत्र पूर्वं सूत्रद्वय विषये यः काशिकः ग्रन्थः वर्तते तस्य विवेचनं पूर्वम् अस्माभिः क्रियते। अनन्तरम् एतस्य सूत्रस्य विषये भाष्यदृष्ट्या विचारः भवति। तदस्य परिमाणम् इति सूत्रविषये अत्र तत् इति प्रथमान्तं पदं तेन प्रथमान्तं यत् प्रातिपदिकसंज्ञकं पदं
तत्र अस्य परिमाणम् इत्यर्थे यथा विहितं प्रत्ययः भवति अतएव अत्र काशिकाकारः भवति प्रति इति प्रथमान्त समर्थात् अस्य षष्ठ्यर्थे यथा विहितं प्रत्ययः भवति यत् प्रथमासमर्थं परिमाणं चेत् तत् भवति। यथा प्रस्थः परिमाणम् अस्य इति विग्रहे अत्र तत्र अत्र ठय प्रत्यय यतो ठय प्रत्यय से अत्र अधिकारः चलति तो ठय प्रत्यय अत्र सामान्यं सूत्रं यद् वर्तते तत्र ठय प्रत्यय से विधानं करोति यत् सूत्रं विशिष्टतया कथितं वर्तते तेन सूत्रेण तस्मात् प्रकृति विशेषात् सः प्रत्ययः भवति। तो अत्र ठय प्रत्ययः भवति प्राग्वते ठय इति सूत्रेण अत्र ठय इति प्रत्ययस्य अत्र अनुवृत्तिः जायते। तो अत्र प्रस्थ शब्दात् ठय प्रत्यय कृते सति प्रास्थिकः राशिः एवमेव खारि शतं परिमाणम् अस्य इति खार शतिकः शतं परिमाणम् अस्ति इति शत्यः शतिकः अर्थात् शता च ठन्यतावशतौ अत्र ठन् प्रत्ययः यत् प्रत्ययः इति प्रत्ययद्वयं भवति तेन शत्यः शतिकः एवं सहस्र शब्दात् अत्र अण् प्रत्ययः सहस्रं परिमाणम् अस्ति सहस्रः द्रोणं परिमाणम् अस्ति द्रोणिकः अत्र ठञ् प्रत्ययः एवं कुडवं परिमाणम् अस्ति कौडविकः अत्रापि ठञ् प्रत्ययः वर्षशतं परिमाणस्य वार्षतिकः अत्रापि ठञ् प्रत्ययः एवमेव वार्षसाहस्रिकः एवं एतेषाम् एवमेव षष्टिः जीवित परिमाणम् अस्य सप्ततिः जीवित परिमाणम् अस्य इत्यत्रापि षष्ठि शब्दात् सप्तति शब्दात् अत्रापि ठञ् प्रत्यय कृते सति साष्ठिकः साप्ततिकः इति प्रयोगः भवति। समर्थ विभक्ति प्रत्ययाश्च पूर्वसूत्रादेव अनुवर्तिष्यते अर्थात् समर्थ विभक्ति ही प्रत्ययार्थ पूर्वसूत्रादेव एतस्य अनुवर्तनं स्यात्। अत्र तदस्य यतो हि सोस्यांश वस्नभृतयः अत्र सः अस्य इत्यस्य अनुवृत्ति अत्रापि स्यात् तदस्य इत्यस्य कथनस्य का आवश्यकता इति प्रश्नः भवति किमर्थं पुनः अनयोः उपादानम् उच्यते पुनः विधानार्थं द्वे षष्टि जीवित परिमाणम् अस्य द्विसाष्टिकः द्विसाप्ततिकः इति पुनर्विधान सामर्थ्यात् अध्ययपूर्वात् द्विगोर् लुग् न भवति अन्यथा लुग् स्यात्। अत्र अग्रे सूत्रं वर्तते संख्यायाः संज्ञा संघ सूत्राध्ययनेषु अत्रापि तदस्य परिमाणि सूत्रस्य अनुवर्तनं वर्तते संख्यावाचिनः प्रातिपदिकात् प्रथमान्तात् अत्र परिमाणोपाधिकात् प्रथमासमर्थात् अस्य षष्ठ्यर्थे यथा विहितं प्रत्ययः भवति संज्ञा संघ सूत्राध्ययनेषु अर्थेषु अर्थात् एतत् प्रत्ययस्य प्रत्यार्थ विशेषणम् अयं शब्दः वर्तते। अग्रे तावत् अत्र एतेषां समेषां पृथक्तया अत्र उदाहरणानि दत्तानि सन्ति यथा संज्ञा विषये संज्ञायां स्वार्थे प्रत्ययः भवति यथा पञ्चैव पञ्चकाः शकुनयः त्रयः एव त्रिकाः शाङ्कलायनाः एवं संघ विषये पंच परिमाणम् अस्य इति पंचकः संघः अष्टकः संघः सूत्र विषये अष्टौ अध्यायः परिमाणम् अस्य सूत्रस्य अष्टकं पाणिनीयम् एवं दशकं वैयाग्रपदीयं त्रिकं काशकृष्णं ननु च अध्याय समूह सूत्र संघे भवति नैतदस्ति प्राणि समूहे संघ शब्दो रूढ़ अर्थात संघ इति पदेनैव सूत्र विषये स्यात् कथम अत्र सूत्रस्य पृथक् निदेशनं कृतं वर्तते उच्यते संघ शब्देन सूत्र संघः न ग्रहीतुं शक्यते संघ शब्देन प्राणि समूहः एव गृह्यते यतो हि प्राणि समूह विषये संघ शब्दः रूढ़ः वर्तते अतः सूत्र संघ विषये तस्य प्रयोगस्य अभावात् अत्र सूत्र शब्दस्य उपदेशः पृथक्तया कृतः सूत्रकारेण। अध्ययन इत्यत्र विषये पंचकः अधीतः
पंचकः अधीतः सप्तकः अधीतः अष्टकः नवकः अत्र सर्वात्र कन् प्रत्ययः वर्तते अधीतिः अध्ययनम् तो एवं तत्संख्या परिमाणं पंचावृत्तयः पंचवाराः पंचरूपाणि अध्ययनस्य इति पंचकम् अध्ययनम् अत्र पंचम शब्दात् कन् प्रत्ययः वर्तते स्तोमे डविधिः पंचदशाद्यर्थः स्तोम विषय अत्र डो प्रत्ययः भवति पंचदश मंत्राः तो पंचदश परिमाणो अस्ति पंचदश मंत्राः अत्र पंचदश स्तोमः पंचदश मंत्राः परिमाणम् अस्य इति पंचदश स्तोमः सप्तदश स्तोमः एकविंशः स्तोमः एवं षन् शतोर डिनिः छन्दसि अत्र षण्णन्तः तत्र षन् शतोर अर्थात अत्र षण्णन्तः यः शब्द अर्थात दशन पंचदशन सप्तदशन एवं रूपेण ये दश तत्र शब्दाः सन्ति एवं शत शब्दः यस्य अन्ते वर्तते यथा 30 चत्वारिंशत् 50 एवं एते शब्दाः एते वर्तन्ते अत्र सर्वत्र डिनि प्रत्ययः भवति अतः पंचदश परिमाणम् अस्य अर्धमासस्य इति पंचदशिनः अर्धमासाः एवं अत्र डिनि प्रत्ययः अत्र भवति एवमेव 30 मासाः परिमाणम् अस्य 30 मासाः 20 इति वक्तव्यम् इत्यभिवार्तिकं वर्तते 20 परिमाणम् अस्य इति विग्रहे पत्र डिनि प्रत्ययकृते 20 अंगिरसः इत्येवम् एते प्रयोगाः अत्र साधिताः वर्तन्ते अनेन सूत्रेण इत्थम् अत्र विचारः काशिका ग्रन्थे विहितः वर्तते भाष्यकारः इति सूत्रद्वयम् आश्रित्य विचारयति संज्ञायां स्वार्थे प्रत्ययः उत्पाद्यः पंचैव इति पंचकाः अर्थात् संज्ञा विषये पंच शब्दात् स्वार्थे प्रत्ययः भवति अत्र परिमाण आदि विषये न भवति तेन पंचैव इति पंचकाः शकुनयः अत्र त्रयः एव इति त्रयः त्रिकाः शाङ्कलायनायः सप्त एव इति सप्तकाः ब्रह्मवृक्षाः एवं रूपेण एतेषां साधनं जायते अत्र एतेभ्यः शब्द अत्र पंच त्रि सप्त प्रभृत सप्त शब्देभ्यः अत्र स्वार्थे कन् प्रत्ययः भवति एवं अत्र ततः परिणामिनि ततः परः प्रत्ययः परिणामिनी इति वक्तव्यम् यतः पंचकः संघः पंच परिमाणम् अस्य इति पंचकः संघः दश परिमाणम् अस्य दशकः संघः जीवित परिमाणे च उपसंख्यानं जीवित परिमाणे च उपसंख्यानं कर्तव्यं जीवित विषये एव कार्यं भवति अन्य तत्र मृत विषये तत्र न भवति षष्टिः जीवित परिमाणम् अस्य इति शाष्टिकः साप्ततिकः अत्र षष्टि शब्दात् सप्तति शब्दात् तत्र ठञ् प्रत्ययः भवति जीवित परिमाणे च इत्यनर्थकं वचनं कालादिति सिद्धत्वात् अत्र एतद् वार्तिकं वर्तते पूर्वम् अत्र एकदेशी वार्तिकम् एतत् एव तत्र वार्तिकद्वयं वर्तते अत्र जीवित परिमाणे च इत्यनर्थकं वचनं जीवित परिमाणे चेत् वचनम् अनर्थकं स्यात् किं कारणं कालादिति सिद्धत्वात् अर्थात् कालात् ठञ् इति सूत्रेण अत्र ठञ् प्रत्ययः कालात् ठक् इति सूत्रादेव अत्र ठक् प्रत्ययेन एवं क्षम्यतां तावत् वदामि यतो हि अत्र सूत्रं भवति एतद् विषये तत् सूत्रमस्ति कालात् इत्येव सूत्रं वर्तते कालात् इत्यस्य अधिकारः तेन कालवाचकात् शब्दात् अत्र ठञ् प्रत्ययः भवति तो कालात् इति सूत्रेण एव अत्र सिद्धे पुनः अत्र किमर्थम् अत्र कृतं वर्तते कालात् इत्येव सिद्धं स्यात् अत्र जीवितग्रहणम् अनर्थकं वर्तते यस्य षष्ठिर्जीवित परिमाणं षष्ठिमसौ भूतो भवति
तत्र तमधिष्ठो भूतो भृतो भावी इत्येव सिद्धं भवति अवश्यं चैतदेव विज्ञेयम् एवं रूपेण एतस्य व्याख्यानम् अत्र कृतं वर्तते। अत्र कैयटः कथयति पूर्वापेक्षा समुच्चयः संघादिषु प्रत्यय विधीयमानः अन्यत्र न प्राप्नोति इति एतद्वचनं वर्तते। एतद्विषये संघादिष्यति इति प्रतीकमादाय अत्र नागेशापि कथयति परमाणिषु इत्यर्थः यत् अत्र हि षष्ठी संख्या संख्येयस्य परिमाणि जीवितद्वारा देवदत्तादिः अत्र उच्यते न तु संघादिः इत्यस्य अत्र अप्राप्ति एवं रूपेण एतस्य व्याख्यानं कृतम्। एतत्सर्वम् एकदेशी भाष्यं वर्तते इति सम्पादकेन प्रतिपादितमस्ति। अग्रे तावत् वार्तिकं वर्तते इह वचने हि लुक् प्रसंगः हि क्रियमाणे लुक् प्रसज्ये द्विसाष्टिकः त्रिसाष्टिकः अनेन सति लुक् भवति तेन सति कस्मान् न भवति आर्हादित्युच्यते। अर्थात आर्हात् इत्यस्य भवति तेन न भवति उच्यते न सिद्ध्यति किं कारणं न हि इमे कालशब्दाः किं तर्हि संख्याशब्दाः अग्रे उच्यते इमेऽपि कालशब्दाः कथं संख्या संख्येये वर्तते तत्र संख्येयः कालः भवति अतः काले कार्यं स्यात् ये तर्हि यः कालः वर्तते स कालशब्दः रमणीयादिषु अति प्रसंगः भवति। रमणीयं कालं भूतः शोभनं कालं भूतः अत्रापि अति प्रसंगः स्यात्। एतद्विषये भाष्यकारः प्रतिपादयति अथ मतमेतत् काले दृष्टः शब्दः कालशब्दः कालं यो न व्यभिचरति अर्थात कालवाची शब्दः यः वर्तते यह काल अर्थम विहाय अन्यत अर्थम न कथयति अन्यम अर्थम न कथयति एवं भूतः शब्दः कालवाची शब्दः कथयति अतएव उचितं तत्र लिखितं वर्तते काले दृष्टः शब्दः कालशब्दः कालं न व्यभिचरति तत्र रमणीयादि शब्दः तथा न वर्तन्ते न हि रमणादि यासु अति प्रसंगा भवति जीवित परिमाणे तु उपसंख्यानं कर्तव्यम् अर्थात जीवित परिमाणे इत्यस्य ग्रहणं करणीयम् इह च उपसंख्यानं कर्तव्यम् वार्षशतिकः वार्षसहस्रिकः किं पुनः कारणं न सिद्ध्यति नहि वर्षशब्दः संख्या शब्दे विषये वर्तते अतः एतस्य उपसंख्यानं करणीयम् किं तर्हि संख्येये वर्तते वर्षशत शब्दः तो एवं तर्हि एत्र विचारः वर्तते। अत्र भाष्यकारः एतद्विषये भिन्नतया किञ्चित् विचारयति। सः कथयति अन्येभ्योऽपि दृश्यते खारशतात्यर्थम् अर्थात अन्येभ्यो विदृश्यते इति वक्तव्यम्। किं प्रयोजनं खारशतादि प्रयोगाणां सिद्धये तेन खारशतं परिमाणम् अस्य इति खारशतिकः राशिः खारसाहस्रिकः राशिः अत्र स्यात् एतदर्थम् अत्र अन्योऽपि दृश्यते इत्यपि कथनीयम्। भाष्यकारः अत्र सिद्धान्ततः विचारयति। सः कथयति अयं तर्हि दोषः प्रदर्श्यते भाष्यकारेण इह वचने ही लुक प्रसंगः इह वचने अर्थात यद एतज्जीत परिमाणे चोपसंख्यानम् इत्यादि यद वर्तते तद विषय कहते इह वचने लुक प्रसंगिता न गुरुमः यत् क्रियमाणे दोषः तत्र कर्तव्यम् किं तर्हि यत् क्रियमाणे न दोषः तत्र कर्तव्यम्। तो अत्र भाष्यकारः प्रतिपादयति यस्मिन् क्रियमाणे दोषः न भवति तत् कर्तव्यम् यस्मिन् क्रियमाणे दोषः वर्तते तन्न कर्तव्यम्। कुत्र क्रियमाणे दोषः वर्तते परमार्हार्थात् तत्र परमार्हार्थात् इत्यत्र क्रियमाणे दोषः वर्तते तत्र हि उपसंख्यानं परमार्हस्य करणीय कर्तव्यं वा न वा कर्तव्यम्। भाष्यकारः कथयति न कर्तव्यम् कालात् इत्येव सिद्धं भवति अतः तद्विषये न किञ्चित् चिन्तनीयम्। ननु चोक्तम नेमे काल शब्दः किं तर्हि संख्या शब्दः ननु चोक्तम इमे काल शब्दः कथम संख्या संख्ये वर्तते अर्थात एत्रे संख्यावाचिनः शब्दाः अपि संख्येयं कालं कथयन्ति इति कृत्वा अत्र दोषः न भवति। ननु चोक्तम यदि तर्हि यो यः शब्दः काले वर्तते स शब्दः काल शब्दः रमणीयदस्ति प्रसंगः भवति इति कस्यचित् कथनं वर्तते तद्विषये तत्र तं निरासयति। भाष्यकारः कथयति उक्तम् अत्र विचारः पूर्वं कृतोऽपि वर्तते। कथं विचारः कृतः वर्तते अनभिधानात् अर्थात् एवं भूताः ये शब्दाः सन्ति तत्र अनभिधानात् रमणीयादिषु अत्र प्रत्ययस्य उत्पत्तिः कालार्थम् आदाय न भवितुमर्हति।
स्तोमे डविधि पंचदशात्यर्थ इति पृथक् वार्तिकं वर्तते। एतत् सूत्रं कथयति यत् स्तोम शब्द विषये ड प्रत्ययः भवति। प्रयोजनं किं वर्तते? पंचदश इत्यादि सिद्धये। यथा पंचदश मंत्राः पंचदश मंत्राः परिमाणम् अस्य स्तोमस्य इति विग्रहे अत्र पंचदश शब्दात् पंचदशन शब्दात् तत्र ड प्रत्ययः भवति। तेन पंचदश स्तोमः सप्तदश स्तोमः इति सिद्ध्यति। तो एवं रूपेण एतस्य सूत्रद्वयस्य तत्र विचारः भगवता भाष्यकारेण अत्र कृतः वर्तते। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।